लिंगपुराण अंतर्गत श्री शिवसहस्रनाम स्तोत्रम्। ऋषय ऊचुः कथं देवेन वै सूतदेवदेवान्महेश्वरात् सुदर्शनाख्यं वै लब्धं वक्तुमर्हसि विष्णुना। सूत उवाच देवानामसुरेन्द्राणामभवच्च सुदारुणः सर्वेषामेव भूतानां विनाशकरणो महान्। ते देवाः शक्तिमुशलैः सायकैर्नतपर्वभिः प्रभिद्यमानाः कुन्तैश्च दुद्रुवुर्भयविह्वलाः। पराजितास्तदा देवा देवदेवेश्वरं हरिं प्रणेमुस्तं सुरेशानं शोकसंविघ्नमानसाः। तान् समीक्ष्याथ भगवान् देवदेवेश्वरो हरिः प्रणिपत्य स्थितान् देवानिदं वचनमब्रवीत्। वत्साः किमिति वै देवाश्च्युतालङ्कारविक्रमाः समागताः ससन्तापा वक्तुमर्हथ सूरताः। तस्य तद्वचनं श्रुत्वा तथा भूताः सुरोत्तमाः प्रणम्याहुर्यथा वृत्तं देवदेवाय विष्णवे। भगवन् देवदेवेश विष्णो जिष्णो जनार्दन दानवैः पीडिताः सर्वे वयं शरणमागताः। त्वमेव देवदेवेश गतिर्नः पुरुषोत्तम त्वमेव परमात्मा हि त्वं पिता जगतामपि। त्वमेव भर्ता हर्ता च भोक्ता दाता जनार्दन हन्तुमर्हसि तस्मात् त्वं दानवान् दानवार्दन। दैत्याश्च वैष्णवैर्ब्राह्मैरौद्रैर्याम्यैः सुदारुणैः कौबेरैश्चैव सौम्यैश्च नैऋत्यैर्वारुणैर्दृढैः वायव्यैश्च तथाग्नेयैरैशानैर्वार्षिकैः शुभैः सौरैरौद्रैस्तथा भीमैः कम्पनैर्जृम्भणैर्दृढैः। अवध्यावरलाभात्ते सर्वे वारिजलोचन सूर्यमण्डलसम्भूतं त्वदीयं चक्रमुद्यतं कुण्ठितं हि दधीचेन च्यवनेन जगद्गुरो। दण्डं शार्ङ्गं तवास्त्रं च लब्धं दैत्यैः प्रसादतः पुरा जलन्धरं हन्तुं निर्मितं त्रिपुरारिणा। रथाङ्गं सुषितं घोरं तेन तान् हन्तुमर्हसि तस्मात् तेन निहन्तव्या नान्यैः शस्त्रशतैरपि। ततो निशम्य तेषां वै वचनं वारिजे क्षणः वाचस्पतिमुखानाः स हरिश्चक्रभृत्स्वयं। श्रीविष्णुरुवाच भो भो देवा महादेवं सर्वैर्देवैः सनातनैः सम्प्राप्य साम्प्रतं सर्वं करिष्यामि दिवौकसाम्। देवा जलन्धरं हन्तुं निर्मितं हि पुरारिणा लब्ध्वा रथाङ्गं तेनैव निहत्य च महासुरान् सर्वान् धुन्धुमुखान् दैत्यानष्टषष्टिशतान् सबान्धवान् क्षणादेव युष्मान् सन्तारयाम्यहम्। सूत उवाच एवमुक्त्वा सुरश्रेष्ठान् सुरश्रेष्ठमनुस्मरन् सुरश्रेष्ठस्तदा श्रेष्ठं पूजयामास शङ्करं। लिङ्गं स्थाप्य यथा न्यायं हिमवच्छिखरे शुभे मेरुपर्वतसङ्काशं निर्मितं विश्वकर्मणा। त्वरिताख्येन रुद्रेण रौद्रेण च धनार्दनः स्नाप्य सम्पूज्य गन्धाद्यैर्ज्वालाकारं मनोरमं
तुष्टावच तदा रुद्रं सम्पूज्याग्नौ प्रणम्य च देवं नाम्नां सहस्रेण भवाद्येन यथाक्रमम् पूजयामास च शिवं प्रणवाद्यं नमोऽन्तकम् देवं नाम्नां सहस्रेण भवाद्येन महेश्वरम् प्रतिनाम सपद्मेन पूजयामास शङ्करम् अग्नौ च नामभिर्देवं भवाद्यैः समिदादिभिः स्वाहान्तैर्विधिवद्भूत्वा प्रत्येकमयुतं प्रभुम् तुष्टावच पुनः शम्भुं भवाद्यैर्भवमीश्वरम् श्रीविष्णुरुवाच भवः शिवो हरो रुद्रः पुरुषः पद्मलोचनः अर्थितव्यः सदाचारः सर्वशम्भुमहेश्वरः ईश्वरस्थाणुरीशानः सहस्राक्षः सहस्रपात् वरीयान् वरदो वन्द्यः शङ्करः परमेश्वरः गङ्गाधरः शूलधरः परार्थैकप्रयोजनः सर्वज्ञः सर्वदेवादिगिरिधन्वा जटाधरः चन्द्रापीडश्चन्द्रमौलिर्विद्वान् विश्वामरेश्वरः वेदान्तसारसन्दोहः कपाली नीललोहितः ध्यानाधारोपरिच्छेद्यो गौरीभर्ता गणेश्वरः अष्टमूर्तिर्विश्वमूर्तिस्त्रिवर्गस्वर्गसाधनः ज्ञानगम्यो दृढप्रज्ञो देवदेवस्त्रिलोचनः वामदेवो महादेवः पाण्डुः परिदृढो दृढः विश्वरूपो विरूपाक्षो वागीशः शुचिरन्तरः सर्वप्रणयसंवादी वृषाङ्को वृषवाहनः ईशः पिनाकी खड्वाङ्गी चित्रवेषश्चिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्माङ्गहृज्जटी कालकालः कृत्तिवासाः सुभगः प्रणवात्मकः उन्मत्तवेषश्चक्षुष्यो दुर्वासा स्मरशासनः दृढायुधस्कन्दगुरुः परमेष्ठीपरायणः अनादिमध्यनिधनो गिरिशो गिरिबान्धवः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमोत्तमः सामान्यदेवः कोदण्डी नीलकण्ठः परश्वधी विशालाक्षो मृगव्याधः सुरेशः सूर्यतापनः धर्मकर्माक्षमक्षेत्रं भगवान् भगनेत्रभित् उग्रः पशुपतिस्तार्क्ष्यप्रियभक्तः प्रियं वदः दाता दयाकरो दक्षः कपर्दीकामशासनः श्मशाननिलयः सूक्ष्मश्मशानस्थो महेश्वरः लोककर्ता भूतपतिर्महाकर्ता महौषधी उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी सोमपोमृतपः सोमो महानीतिर्महामतिः अजातशत्रुरालोकः सम्भाव्यो हव्यवाहनः लोककारो वेदकारः सूत्रकारः सनातनः महर्षिः कपिलाचार्यो विश्वदीप्तिस्त्रिलोचनः पिनाकपाणिर्भूर्देवः स्वस्तिदः स्वस्तिकृत्सदा त्रिधामासौ भगः शर्वः सर्वज्ञः सर्वगोचरः ब्रह्मदृग्विश्वसृक्सर्गः कर्णिकारः प्रियः कविः शाखो विशाखो गोशाखः शिवो नैकः क्रतुः समः गङ्गाप्लवोदको भावः सकलस्थपतिस्थिरः विजितात्मा विधेयात्मा भूतवाहनसारथिः सगणो गणकार्यश्च सुकीर्तिश्छिन्नसंशयः कामदेवः कामपालो भस्मोद्धूलितविग्रहः
भस्मप्रियो भस्मशायी कामी कान्तः कृतागमः समायुक्तो निवृत्तात्मा धर्मयुक्तः सदाशिवः चतुर्मुखश्चतुर्बाहुर्दुरावासो दुरासदः दुर्गमो दुर्लभो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुतन्तुस्तन्तुवर्धनः शुभाङ्गो लोकसारङ्गो जगदीशो मृताशनः भस्मशुद्धिकरो मेरुरोजस्वी शुद्धविग्रहः हिरण्यरेतास्तरणिर्मरीचिर्महिमालयः महाह्रदो महागर्भः सिद्धवृन्दारवन्दितः व्याघ्रचर्मधरो व्याली महाभूतो महानिधिः अमृताङ्गो मृतवपुः पञ्चयज्ञः प्रभञ्जनः पञ्चविंशतितत्त्वज्ञः पारिजातः परावरः सुलभः सुव्रतः शूरो वाङ्मयैकनिधिर्निधिः वर्णाश्रमगुरुर्वर्णी शत्रुजिच्छत्रुतापनः आश्रमक्षपनक्षामो ज्ञानवानचलोचलः प्रमाणभूतो दुर्ज्ञेयः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणराशिर्गुणाकरः अनन्तदृष्टिरानन्दो दण्डो दमयिता दमः अभिवाद्यो महाचार्यो विश्वकर्मा विशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नो जितकामो जितप्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजापतिः तपस्वी तारको धीमान् प्रधानः प्रभुरव्ययः लोकपालोऽन्तर्हितात्मा कल्यादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञो नियमो नियमाश्रयः चन्द्रसूर्यः शनिः केतुर्विरामो विद्रुमच्छविः भक्तिगम्यः परं ब्रह्म मृगबाणार्पणो नघः अद्रिराजालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्माचलस्त्वष्टा माङ्गल्यो मङ्गलावृतः महातपा दीर्घतपास्थविष्ठस्थविरोद्धुवः अहः संवत्सरो व्याप्तिः प्रमाणं परमं तपः संवत्सरकरो मन्त्रः प्रत्ययः सर्वदर्शनः अधः सर्वेश्वरस्निग्धो महारेता महाबलः योगी योग्यो महारेताः सिद्धसर्वादिरग्निदः वसुर्वसुमनः सत्यः सर्वपापहरो हरः अमृतः शाश्वतः शान्तो बाणहस्तः प्रतापवान् कमण्डलुधरो धन्वी वेदाङ्गो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनेता दुराधरः अतीन्द्रियो महामायः सर्वावासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् सर्वहार्यमितो गतिः बहुश्रुतो बहुमयो नियतात्मा भवोद्भवः ओजस्तेजोद्युतिकरो नर्तकः सर्वकामकः नृत्यप्रियो नृत्यनिर्त्यः प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रः सन्मानः सारसंप्लवः युगादिकृत्युगावर्तो गम्भीरो वृषवाहनः इष्टो विशिष्टः शिष्टेष्टः शरभः शरभो धनुः अपान्निधिरधिष्ठानं विजयो जयकालवित् प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरिः विरोचनः सुरगणो विद्येशो विबुधाश्रयः बालरूपो बलोन्माथी विवर्तो गहनो गुरुः
करणं कारणं कर्ता सर्वबन्धविमोचनः विद्वत्तमो वीतभयो विश्वभर्ता निशाकरः व्यवसायो व्यवस्थानस्थानदो जगदादिजः दुन्दुभो ललितो विश्वो भवात्मात्मनि संस्थितः वीरेश्वरो वीरभद्रो वीरः वीरभृद्विराट् वीरचूडामनिर्वेत्ता तीव्रनादो नदीधरः आज्ञाधारस्त्रिशूली च शिपिविष्टः शिवालयः वालखिल्यो महाचापस्तिग्मांशुर्निधिरव्ययः अभिरामः सुशरणः सुब्रह्मण्यः सुधापतिः मघवा कौशिको गोमान् विश्रामः सर्वशासनः ललाटाक्षो विश्वदेहः सारसंसारचक्रभृत् अमोघदण्डी मध्यस्थो हिरण्यो ब्रह्मवर्चसी परमार्थः परमयः शम्बरो व्याघ्रकोनलः रुचिर्वररुचिर्वन्द्यो वाचस्पतिरहर्पतिः रविर्विरोचनस्कन्दः शास्ता वैवस्वतो जनः युक्तिरुन्नतकीर्तिश्च शान्तरागः पराजयः कैलासपतिः कामारिः सवितारविलोचनः विद्वत्तमो वीतभयो विश्वहर्ता निवारितः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवा विश्वसहो ध्येयो दुःस्वप्ननाशनः उत्तारको दुष्कृतिः दुर्धर्षो दुःसहो भयः अनादिर्भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वभर्ता सुधीरो रुचिराङ्गदः जननो जनजन्मादिः प्रीतिमान् नीतिमान्नयः विशिष्टः काश्यपो भानुर्भीमो भीमपराक्रमः प्रणवः सत्पथाचारो महाकायो महाधनुः जन्माधिपो महादेवः सकलागमपारगः तत्त्वातत्त्वविवेकात्मा विभूष्णुर्भूतिभूषणः ऋषिर्ब्राह्मणविज्जिष्णुर्जन्ममृत्युजरातिगः यज्ञो यज्ञपतिर्यज्वा यज्ञान्तो मोघविक्रमः महेन्द्रो दुर्भरः सेनी यज्ञोऽङ्गो यज्ञवाहनः पञ्चब्रह्मसमुत्पत्तिर्विश्वेशो विमलादयः आत्मयोनिरनाद्यन्तो षड्विंशः सप्तलोकधृक् गायत्रीवल्लभः प्रांशुर्विश्वावासः प्रभाकरः शिशुर्गिरिरतः सम्राट् सुषेणः सुरशत्रुः अमोघोरिष्टमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिरनुज्योतिरात्मज्योतिरचञ्चलः पिङ्गलः कपिलश्मश्रुः शास्त्रनेत्रस्त्रयीतनुः ज्ञानस्कन्धो महाज्ञानी निरुत्पत्तिरुपप्लवः भगो विवस्वानादित्यो योगाचार्यो बृहस्पतिः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः नक्षत्रमाली राकेशः साधिष्ठानः षडाश्रयः पवित्रपानिः पापारिर्मणिपूरो मनोगतिः हृत्पुण्डरीकमासीनः शुक्लः शान्तो वृषाकपिः विष्णुर्ग्रहपतिः कृष्णः समर्थो नर्थनाशनः अधर्मशत्रुरक्षय्यः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्धितैषिः सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान्नानाभूतधरोध्वनिः अरोगो नियमाध्यक्षो विश्वामित्रो द्विजोत्तमः बृहज्योतिः सुधामा च महाज्योतिरनुत्तमः मातामहो मातरिश्वानभस्वान्नागहारधृक्
पुलस्त्यः पुलहोगस्त्यो जातु कर्ण्यः पराशरः निरावरणधर्मज्ञो विरिञ्चो विष्टरश्रवाः आत्मभूरनिरुद्धोत्रिर्ज्ञानमूर्तिर्महायशाः लोकचूडामनिर्वीरश्चण्डसत्यपराक्रमः व्यालकल्पो महाकल्पो महावृक्षः कलाधरः अलङ्करिष्णुस्त्वचलो रोचिष्णुर्विक्रमोत्तमः आशुशब्दपतिर्वेगी प्लवनः शिखिसारथिः असंसृष्टोतिथिः शक्रः प्रमाथी पापनाशनः वसुश्रवाः कव्यवाहः प्रतप्तो विश्वभोजनः जर्यो जराधिशमनो लोहितश्च तनूनपात् पृषदश्वो नभोजो निःसुप्रतीकस्तमिस्रः निदाघस्तपनो मेघः पक्षः परपुरञ्जयः मुखानिलस्सु निष्पन्नः सुरभिः शिशिरात्मकः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः अङ्गिरामुनिरात्रेयो विमलो विश्ववाहनः पावनः पुरुजिच्छक्रस्त्रिविद्यो नरवाहनः मनोबुद्धिरहङ्कारक्षेत्रज्ञक्षेत्रपालकः तेजो निधिर्ज्ञाननिधिर्विपाको विघ्नकारकः अधरोऽनुत्तरो ज्ञेयो ज्येष्ठो निःश्रेयसालयः शैलो नगस्तनुर्दोहो दानवारिररिन्दमः चारुधीर्जनकश्चारुविशल्यो लोकशल्यकृते चतुर्वेदश्चतुर्भावश्चतुरश्चतुरप्रियः आम्नायोऽथ समाम्नायस्तीर्थदेवः शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्वाहको न्यायो न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डो विरूपो विकृतो दण्डी दान्तो गुणोत्तमः पिङ्गलाक्षोऽथ हर्यक्षो नीलग्रीवो निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकभृत् पद्मासनः परं ज्योतिः परावरफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः परावरज्ञो बीजेशः सुमुखः सुमहास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरमहाश्रयः देवादिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो दिव्यो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः ईड्यो नीशः सुरव्याघ्रो देवसिंहो दिवाकरः विबुधाग्रवरः श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखिः श्रीपर्वतप्रियः जयस्तम्भो विशिष्टम्भो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नन्दी नन्दीश्वरो नग्नो नग्नौ व्रतधरः शुचिः लिङ्गाध्यक्षः सुराध्यक्षो युगाध्यक्षो युगावहः स्ववशः सवशः स्वर्गस्वरः स्वरमयस्वनः बीजाध्यक्षो बीजकर्ता धनकृद्धर्मवर्धनः दम्भो दम्भो महादम्भः सर्वभूत महेश्वरः श्मशाननिलयस्तिष्यः सेतुरप्रतिमाकृतिः लोकोत्तरस्फुटालोकस्त्र्यम्बको नागभूषणः अन्धकारिर्मखद्वेषी विष्णुकन्धरपातनः वीतदोषोक्षयगुणो दक्षारिः पूषादन्तहृत् धूर्जटिः खण्डपरशुः सकलो निष्कलो नघः
आधारः सकलाधारः पाण्डुराभो मृडो नटः पूर्णः पूरयिता पुण्यः सुकुमारः सुलोचनः सामगेयः प्रियकरः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो जटिलो जीवितेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुप्रियः सद्गतिः सत्कृतिः सक्तः कालकण्ठः कलाधरः मानी मान्यो महाकालः सद्भूतिः सत्परायणः चन्द्रसौञ्जीवनः शास्ता लोकगूढोमराधिपः लोकबन्धुर्लोकनाथः कृतज्ञः कृतिभूषणः अनपाय्यक्षरः कान्तः सर्वशस्त्रभृताम्बरः तेजोमयोद्युतिधरो लोकमायोग्रणीरणुः शुचिस्मितः प्रसन्नात्मा दुर्जयो दुरतिक्रमः ज्योतिर्मयो निराकारो जगन्नाथो जलेश्वरः तुम्बवीणी महाकायो विशोकः शोकनाशनः त्रिलोकात्मा त्रिलोकेशः शुद्धः शुद्धिरथाक्षजः अव्यक्तलक्षणो व्यक्तो व्यक्तां व्यक्तो विशाम्पतिः वरशीलो वरतुलो मानो मानधनो मयः ब्रह्मा विष्णुः प्रजापालो हंसो हंसगतिर्यमः वेदाधाता विधाता च अत्ता हर्ता चतुर्मुखः कैलासशिखरावासी सर्वावासी सतां गतिः हिरण्यगर्भो हरिणः पुरुषः पूर्वजः पिता भूतालयो भूतपतिर्भूतिदो भुवनेश्वरः संयोगी योगविद् ब्रह्मा ब्रह्मण्यो ब्राह्मणप्रियः देवप्रियो देवनाथो देवज्ञो देवचिन्तकः विषमाक्षः कलाध्यक्षो वृषाङ्को वृषवर्धनः निर्मदो निरहङ्कारो निर्मोहो निरुपद्रवः दर्पः दर्पितो दृप्तः सर्वर्तुपरिवर्तकः सप्तजिह्वः सहस्रार्चिः स्निग्धः प्रकृतिदक्षिणः भूतभव्यभवन्नाथः प्रभवो भ्रान्तिनाशनः अर्थो नर्थो महाकोशः परकार्यैकपण्डितः निष्कण्टकः कृतानन्दो निर्व्याजो व्याजमर्दनः सत्त्ववान् सात्विकः सत्यकीर्तिस्तम्भकृतागमः अकम्पितो गुणग्राही नैकात्मानैककर्मकृते सुप्रीतः सुमुखः सूक्ष्मः सुकरो दक्षिणो नलः स्कन्धस्कन्धधरो धुर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसहो विदग्धः सर्ववाहनः अधृतः स्वधृतः साध्यः पूर्तमूर्तिर्यशोधरः वराहशृङ्गधृक्वायुर्बलवानेकनायकः श्रुतिप्रकाशः श्रुतिमानेकबन्धुरनेकधृक् श्रीवल्लभशिवारम्भः शान्तभद्रः समञ्जसः भूषयो भूतिकृत् भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी कलावपुः सत्यव्रतमहात्यागी निष्ठा शान्तिपरायणः परार्थवृत्तिर्वरदो विविक्तः श्रुतिसागरः अनिर्विण्णो गुणग्राही कलङ्काङ्कः कलङ्कः स्वभावरुद्रो मध्यस्थः शत्रुघ्नो मध्यनाशकः शिखण्डी कवची शूली चण्डी मुण्डी च कुण्डली मेखली कवची खड्गी मायी संसारसारथिः अमृत्युः सर्वदृक्सिंहस्तेजो राशिर्महामणिः असङ्ख्येयो प्रमेयात्मा वीर्यवान् कार्यकोविदः वेद्यो वेदार्थविद् गोप्ता सर्वाचारो मुनीश्वरः अनुत्तमो दुराधर्षो मधुरः प्रियदर्शनः
सुरेशः शरणं सर्वः शब्दब्रह्मसतां गतिः कालभक्षः कलङ्कारिः कङ्कणीकृतवासुकिः महेश्वासो महीभर्ता निष्कलङ्को विशृङ्खलः द्युमनिस्तरनिर्धन्यः सिद्धिदः सिद्धिसाधनः निवृत्तः संवृतः शिल्पो व्यूढोरस्को महाभुजः एकज्योतिर्निरातङ्को नरो नारायणप्रियः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः स्तव्यस्तव प्रियस्तोतां व्यासमूर्तिरनाकुलः निरवद्यपदोपायो विद्याराशिरविक्रमः प्रशान्तबुद्धिरक्षुद्रक्षुद्रः नित्यसुन्दरः धैर्याग्र्यधुर्योधात्रीशः शाकल्यः शर्वरीपतिः परमार्थगुरुर्दृष्टिर्गुरुराश्रितवत्सलः रसो रसज्ञः सर्वज्ञः सर्वसत्त्वावलम्बनः सूत उवाच एवं नाम्नां सहस्रेण तुष्टाववृषभध्वजं स्नापयामास च विभुः पूजयामास पङ्कजैः परीक्षार्थं हरेः पूजा कमलेषु महेश्वरः गोपयामास कमलं तदैकं भुवनेश्वरः हृतपुष्पो हरिस्तत्र किमिदं त्वभ्यचिन्तयन् ज्ञात्वा स्वनेत्रमुद्धृत्य सर्वसत्त्वावलम्बनं पूजयामास भावेन नाम्ना तेन जगद्गुरुं ततस्तत्र विभुर्दृष्ट्वा तथा भूतं हरो हरिं तस्मादवतताराशु मण्डलात् पावकस्य च कोटिभास्करसङ्काशं जटामुकुटमण्डितं ज्वालामालावृतं दिव्यं तीक्ष्णदंष्ट्रं भयङ्करं शूलटङ्क गदाचक्रकुन्तपाशधरं हरं वरदाभयहस्तं च द्वीपिचर्मोत्तरीयकम् इत्थं भूतं तदा दृष्ट्वा भवं भस्मविभूषितं हृष्टो नमश्चकाराशु देवदेवं जनार्दनः दुद्रुवुस्तं परिक्रम्य सेन्द्रादेवास्त्रिलोचनं चचाल ब्रह्मभुवनं चकम्पे च वसुन्धरा ददाह तेजस्तच्छम्भोः प्रान्तं वैशतयोजनम् अधस्ताच्चोद्भतश्चैव हाहेत्यकृतभूतले तदा प्राह महादेवः प्रहसन्निव शङ्करः सम्प्रेक्ष्य प्रणयात् विष्णुं कृताञ्जलिपुटं स्थितं ज्ञातं मयेदमधुना देवकार्यं जनार्दन सुदर्शनाख्यं चक्रं च ददामि तव शोभनम् यद्रूपं भवता दृष्टं सर्वलोकभयङ्करं हिताय तव यत्नेन तव भावाय सुव्रत शान्तं व्रणाजिरे विष्णो देवानां दुःखसाधनं शान्तस्य चास्त्रं शान्तं स्याच्छान्तेनास्त्रेण किं फलम् शान्तस्य समरे चास्त्रं शान्तिरेव तपस्विनां योद्धुः शान्त्या बलच्छेदः परस्य बलवृद्धिदः देवैरशान्तैर्यद्रूपं मदीयं भावयाव्ययम् किमायुद्धेन कार्यं वै योद्धुं देवारिसूदन क्षमायुधिन कार्यं वै योद्धुं देवारिसूदन अनागते व्यतीते च दौर्बले स्वजनोत्करे अकालिके त्वधर्मे च अनर्थे वारिसूदन एवमुक्त्वा ददौ चक्रं सूर्यायुतसमप्रभं नेत्रं च नेता जगतां प्रभुर्वै पद्मसन्निभं तदा प्रभृतितं प्राहुः पद्माक्षमिति सुव्रतं दत्वैनं नयनं चक्रं विष्णवे नीललोहितः
पस्पर्शचकराभ्यां वै सुशुभाभ्यामुवाचः वरदोऽहं वरश्रेष्ठवरान् वरय चेप्सितान् भक्त्या वशीकृतो नूनं त्वयाहं पुरुषोत्तम इत्युक्तो देवदेवेन देवदेवं प्रणम्यतं त्वयि भक्तिर्महादेव प्रसीद वरमुत्तमम् नान्यमिच्छामि भक्तानामार्तयो नास्ति यत्प्रभो तच्छ्रुत्वा वचनं तस्य दयावान् सुतरां भवः पस्पर्श च ददौ तस्मै श्रद्धां शीतांशुभूषणः प्राह चैवं महादेवः परमात्मानमच्युतं मयि भक्तश्च वन्द्यश्च पूज्यश्चैव सुरासुरैः भविष्यति न सन्देहो मत्प्रसादात् सुरोत्तम यदा सती दक्षपुत्री विनिन्द्यैव सुलोचना मातरं पितरं दक्षं भविष्यति सुरेश्वरी दिव्या हैमवती विष्णो तदा त्वमपि संव्रत भगिनीं तव कल्याणीं देवीं हैमवतीमुमां नियोगात् ब्रह्मणः साध्वीं प्रदास्यसि ममैव ताम् मत्सम्बन्धी च लोकानां मध्ये पूज्यो भविष्यसि मां दिव्येन च भावेन तदा प्रभृति शङ्करं द्रक्ष्यसे च प्रसन्नेन मित्रभूतमिवात्मना इत्युक्त्वान्तर्दधे रुद्रो भगवान् नीललोहितः जनार्दनोऽपि भगवान् देवानामपि सन्निधौ अयाचत महादेवं ब्रह्माणं मुनिभिः समं मया प्रोक्तं स्तवं दिव्यं पद्मयोने सुशोभनं यः पठेत् शृणुयाद्वापि श्रावयेद्वा द्विजोत्तमान् प्रतिनाम्नि हिरण्यस्य दत्तस्य फलमाप्नुयात् अश्वमेधसहस्रेण फलं भवति तस्य वै घृताद्यै स्नापयेत् रुद्रं स्थाल्या वै कलशैः शुभैः नाम्नां सहस्रेणानेन श्रद्धया शिवमीश्वरं सोऽपि यज्ञसहस्रस्य फलं लब्ध्वा सुरेश्वरैः पूज्यो भवति रुद्रस्य प्रीतिर्भवति तस्य वै तथास्त्विति तथा प्राह पद्मयोनेर्जनार्दनं जग्मतुः प्रणिपत्यैनं देवदेवं जगद्गुरुं तस्मान्नाम्नां सहस्रेण पूजयेदनघोद्विजाः जपेन्नाम्नां सहस्रं च स याति परमां गतिम् इति श्रीलिङ्गमहापुराणे पूर्वभागे सहस्रनामभिः पूजनात् विष्णुचक्रलाभो नाम अष्टनवतितमोऽध्यायः। नमः पार्वतीपतये। हर हर महादेव। सद्गुरुस्वामिनः जय।